श्री गणेश अष्टक स्तोत्र पुनरन्यत् प्रवक्ष्यामि स्तोत्रं गणाधिपस्य च सर्वसिद्धिकरं पूतं सर्वाभीष्टफलप्रदम् एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मुञ्जकृष्णजिनाधरं नागयज्ञोपवीतकं बालेन्दुकलिकामौलिं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महाबाहुं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृकापरिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषणं कामरूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रसुरश्रेष्ठं चारुकर्णविभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्वैः सिद्धविद्याधरे सदा स्तूयमानं महादेहं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठे नरः सर्वसिद्धिमवाप्नोति रुद्रलोके महीयते।